मिस्र देशस्य संयुक्त राज्य अमेरिकायाः च ऐतिहासिक यात्रानन्तरं स्वदेशं प्रत्यागतः प्रधानमन्त्री मोदी। प्रधानमन्त्री मिस्र यात्राम् ऐतिहासिकीं संसूचितवान्। उक्तवान् अनया यात्रया देशयोः सम्बन्धाः ऊर्जान्विताः जाताः। मिस्र यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी मिस्र राष्ट्रपतिना अब्देल फतेह अल सीसी इत्यनेन सह कृतवान् द्विपक्षीयं मेलनम्। देशाभ्यां द्विपक्षीय सहयोगाय लिखितः नूतनाध्यायः। ऐतिहासिके रणनीतिके च सहमतिपत्रे हस्ताक्षराणि। मिस्र देशस्य ऑर्डर ऑफ द नाइल इत्यनेन सम्माननेन सम्मानितः मोदी। संयुक्त राज्य अमेरिकायाः राष्ट्रपतिः जो बाइडेन इत्येषः भारतेन सह मैत्रीं विश्वस्य महत्वपूर्ण मैत्रीत्वेन प्रतिपादितवान्। प्रधानमन्त्री मोदी अपि बाइडेन इत्येतस्य वचनेषु सहमतिं निदर्श्य उक्तवान् वैश्विक हिताय महाशक्तिः अस्ति अवयोः मैत्री। G20 इत्यस्य समूहवर्ति देशानाम् आधारभूत संरचना कार्यसमूहस्य तृतीयम् उपवेशनम् अद्य आरभ्यते उत्तराखण्डस्य नरेन्द्रनगरे। देशस्य आधारभूत संरचनानाम् आह्वान विषये तत्र भविष्यति चर्चा। विविध विषयेषु उच्चस्तरीयं संबोधनादिकं च भविष्यति। दिल्ली मध्यप्रदेश हिमाचल प्रदेश राज्येषु अथ च मुंबई महानगरे अद्य अस्ति अतिवृष्टेः संभावना। तत्रैव उत्तराखण्डे अतिवृष्टिकारणेन केदारनाथ यात्रा स्थगिता। असम राज्ये ऋतुपरिस्थितिः अधुना भद्रायते, येन तत्र जलौघस्थितिः सम्यक् जायते। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। मिस्र देशस्य संयुक्त राज्य अमेरिकायाः च सफल यात्रानन्तरं प्रधानमन्त्री नरेन्द्र मोदी स्वदेशं प्रत्यागतः। एतस्मिन् अवधौ विमानस्थले तदीयं भव्यं स्वागतं जातम्। प्रधानमन्त्रिणः स्वागतार्थं भाजपेति दलाध्यक्षः जेपी नड्डा अन्ये गणमान्याः च उपस्थिताः अभूवन्। मिस्र देशस्य यात्रायाः पूर्वं प्रधानमन्त्री मोदी संयुक्त राज्य अमेरिकायाः राजकीय यात्राम् आसीत्, यत्र तदीयम् आतिथ्यम् अत्युत्साहेन विहितमासीत्। प्रधानमन्त्रिणः यात्रया उभाभ्यां देशाभ्यां सह भारतीय सम्बन्धानां नूतनः कश्चन अध्यायः लिखितः जातः। प्रधानमन्त्री नरेन्द्र मोदी मिस्र देशस्य राष्ट्रपतिना अब्देल फतेह अल सीसी इत्येतेन सह कायरो नगरे द्विपक्षीय वार्तालापं कृतवान्। द्वयोः देशयोः मध्ये सामरिक सहयोगस्य अधिक सुदृढीकरणोपायानां विषये चर्चां कृतवन्तौ, यत्र व्यापारः, निवेशः, रक्षा सुरक्षा, नवीकरणीयोर्जा, संस्कृतिः, जनसम्पर्कः च इत्येते उपविषयाः सम्मिलिताः सन्ति। द्वाभ्यां नेतृभ्यां भारत-मिस्र सम्बन्धस्य सम्पूर्णतः समीक्षा कृता। आर्थिक सांस्कृतिक सम्बन्धानाम् इतोपि संवर्धनार्थं च द्वयोः मध्ये सहमतिः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी मिस्र देशस्य ऑर्डर ऑफ द नाइल इति सर्वोच्च राजकीय सम्माननेन सम्मानितः। मिस्र देशस्य राष्ट्रपतिः अब्दुल फतेह अल सीसी इत्येषः कायरो स्थाने प्रधानमन्त्रिणे मोदिने एतत् सम्माननम् उपायनीकृतवान्। इतः पूर्वम् अपि अनेके प्रमुख देशाः प्रधानमन्त्रिणं नरेन्द्र मोदिनं स्वीय सर्वोच्च नागरिक सम्मानैः सभाचितवन्तः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी भारत संयुक्त राज्य अमेरिकयोः मैत्रीं वैश्विक हितार्थं बृहत् सामर्थ्यत्वेन निरूप्य जगते अधिकस्थायित्व प्रतिपादकाम् उक्तवान्। प्रधानमन्त्रिणः टिप्पणी एषा संयुक्त राज्य अमेरिकीय राष्ट्रपतेः ट्वीट सन्देशस्य प्रत्युत्तरे आगता अस्ति। तेन तत्र लिखितं यत् अहं साकल्येन भवता सहमतः अस्मि। देशद्वयगता मैत्री वैश्विक हिताय सामर्थ्यं प्रदास्यति। एषा जगते अधिकस्थायित्व प्रतिपादिका सेत्स्यति। एतया च देशद्वयस्य विकासः, नागरिकेभ्यः च लाभाः अवाप्स्यन्ते। G20 इत्यस्य समूहवर्ति देशानाम् आधारभूत संरचना कार्यसमूहस्य
तृतीयम् उपवेशनम् अद्य उत्तराखण्डस्य नरेन्द्रनगरे आरभ्यते। एतदुपवेशनम् अस्य मासस्य 28 दिनाङ्कं यावत् प्रचलिष्यति। टिहरी नगरे अथ उपवेशनस्थलस्य समीपवर्तिषु स्थलेषु अपि पर्याप्तसुरक्षा व्यवस्था कृता अस्ति। उपवेशनाय वैदेशिकाः प्रतिनिधयः देहरादून नगरम् आगताः सन्ति। तेषां पारम्परिकं स्वागतं तिलकेन, पुष्पमालाभिः, राज्यस्य पारम्परिकवाद्यैः अथ स्थानीय नृत्य प्रदर्शनादिभिः च क्रियमाणमस्ति। त्रिदिवसीये उपवेशने एतस्मिन् देशस्य आधारभूत संरचनानाम् आह्वानविषये चर्चा भविष्यति। स्थायी नगराणां कृते दिङ्निर्देशपुरस्सरं नीतीः निर्मातुम् उच्चस्तरीयं सम्बोधनादिकं च भविष्यति। वैदेशिकाः प्रतिनिधयः तावत् ऋषिकेशे गङ्गानीराजनस्थले भागं ग्रहीष्यन्ति। उत्तराखण्डस्य समृद्धसंस्कृत्या च परिचिताः भविष्यन्ति। मोदी प्रशासनस्य नववर्ष सम्पूर्तेः अनुषङ्गेण नागरिकान् यावत् एतद् अवधिकोपलब्धिजातं परिगणयितुं बहुधा जनसभाः आयोज्यन्ते। एतासामेव जनसभानाम् आयोजनक्रमे तेलंगाना राज्यस्य कुर्नूल नगरे भाजपा इत्येतत् दलीयाध्यक्षः जेपी नड्डाः प्रत्यपादयत् यत् स्वच्छ भारतस्य अभियानान्तर्गतं 11 कोटितः अपि अधिकाः व्यक्तिगत शौचालयाः निर्मिताः। यदा सम्पूर्णः हि देशः कोरोना महामार्याः दुष्प्रभावेण ग्रस्तः आसीत् तदा प्रधानमन्त्री नरेन्द्र मोदी स्वीय दूरदृष्टिसमन्विताभिः नीतिभिः विश्वस्मिन् विश्वे देशस्य अर्थव्यवस्थां पञ्चमीं बृहत्तमीं अर्थव्यवस्थां कर्तुं सफलः अभवत् इति। जब मैं मोदी जी के नेतृत्व में भारत के 9 साल सेवा, सुशासन और गरीब कल्याण की बात करता हूं तो गांव, गरीब, वंचित, पीड़ित, शोषित, दलित, हमारे युवा भाई, हमारे किसान भाई, हमारी महिलाएं, बहनें, इनको सशक्तिकरण करने का काम किया तो नरेंद्र मोदी जी की नीतियों ने किया। यह हमको ध्यान में रखना चाहिए। जब हम बात करते हैं प्रधानमंत्री गरीब कल्याण अन्न योजना की तो 80 करोड़ की जनता को 5 किलो गेहूं या 5 किलो चावल, 1 किलो दाल और 1 किलो नमक देने का काम किसी और ने नहीं किया, नरेंद्र मोदी ने 80 करोड़ की जनता को दिया। जेपी नड्डाः प्रत्यपादयत् यत् केन्द्र प्रशासनं तेलंगाना राज्यस्य सतत विकासाय प्रतिबद्धमस्ति। अथ राज्यगत प्रशासनस्य अतिवाद्याचारात् जनान् निष्क्रामयितुं यथापेक्षं समाचरति इति। मुझे दुख इस बात का है कि तेलंगाना पीछे रह गया और एक परिवार तेलंगाना का शोषण करके आगे बढ़ने का प्रयास किया। यह सबसे बड़ी दुर्भाग्य की बात है। और जब मैं एक परिवार बोलता हूं तो ये केसीआर का परिवार, खुद केसीआर, उनका बेटा, उनकी बेटी, आने वाले समय में उनके वंश से पैदा होने वाली संतान, यही भारत राज्य समिति बन गई है। बाकी तेलंगाना को पीछे ढकेल दिया। इस बात का मुझे दुख है। जून मासिके 27 दिने मध्यप्रदेश प्रवासावधौ भोपाल नगरे प्रधानमंत्री नरेन्द्र मोदी मेरा बूथ सबसे मजबूत इत्येतस्मिन् अभियानान्तर्गते कार्यक्रमे सम्मिलितः भविष्यति। भोपालस्य मोतीलाल नेहरू स्टेडियम इत्यत्र आयोक्ष्यमाणे एतस्मिन् हि कार्यक्रमे 34 राज्येभ्यः अथ च केन्द्रशासितप्रदेशेभ्यः चिताः 300 कार्यकर्तारः सम्मिलिताः भविष्यन्ति। कार्यक्रमानुसारेण देशस्य 10 लक्ष केन्द्राणि अत्र युक्तानि भविष्यन्ति। सर्वेषु केन्द्रेषु अथ च मण्डलेषु प्रधानमन्त्रिणः कार्यक्रमस्य प्रसारणं भविष्यति। प्रधानमन्त्रिणः एतं प्रवासम् अवलम्ब्य भाजपेति दलस्य कार्यकर्तारः अत्यन्तम् उत्साहिताः सन्ति। दिल्ली, मध्य प्रदेश, हिमाचल
हिमाचलप्रदेशराज्येषु अथ च मुम्बै महानगरे अद्य अतिवृष्टेः सम्भावना अस्ति। हिमाचलप्रदेशे अतिवृष्ट्या स्थितिः बहुधा अभद्रा जायमाना अस्ति। ऋतुविज्ञानविभागेन अग्रिमचतुर्विंशतिहोरासु इतोपि अधिकवृष्टेः सम्भावना प्रकटिता अस्ति। अथ अपरत्र भोपाले अपि वृष्टिवशात् जनाः आतपात् श्रान्तिं लभमानाः सन्ति। उत्तराखण्डे ऋतुगतपरिस्थितेः दुष्प्रभावः केदारनाथ यात्रायामपि आपतितः। श्रद्धालुसुरक्षाम् अवलम्ब्य केदारनाथ यात्रा अग्रिमादेशं यावत् स्थगिता अस्ति। राजधानीं देहरादूनम् उत्तरकाशीं रुद्रप्रयागं च समेत्य राज्यस्य अनेकेषु प्रभागेषु सततं वृष्टिः जायते। रुद्रप्रयागे च अतिवृष्टिकारणेन श्रद्धालूनां सुरक्षाविषयम् अवधाय केदारनाथ यात्रा अग्रिमम् आदेशं यावत् अवरोधिता अस्ति। असम राज्ये जलप्लवस्थित्यां साम्प्रतं वृष्ट्यवसानवशात् परिष्कारः जायते। यद्यपि राज्यस्य 19 जनपदेषु प्रायः 5 लक्षं जनाः अधुना अपि जलप्लवपरे कष्टे सन्ति। राज्ये 54 राजस्वमण्डलानाम् आहत्य 38,015 ग्रामाः विशिष्य दुष्प्रभाविताः सन्ति। 66,14 प्रहलमिते क्षेत्रे तावत् सस्यानाम् अधिकक्षतिः जाता अस्ति। जलप्लवस्थित्याम् एतस्यां नलबाड़ी जनपदे एकः जनः मृतः। जलप्लववशात् हि अनेकेषु जनपदेषु तटबन्धाः, मार्गाः, सेतवः, अन्याः च आधारभूतसंरचनाः क्षतिग्रस्ताः जाताः सन्ति। राज्यप्रशासनेन जलप्लवदुस्थित्याम् अधिकग्रस्तेभ्यः जनपदेभ्यः साहाय्योद्धारकार्याणि तीव्रगत्या सम्पाद्यन्ते। एतदर्थं केन्द्रीयराज्यापत् प्रतीकारबलाभ्यां सम्मिल्य यथापेक्षं कार्याणि विधीयन्ते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।